व्याख्या मुद्रां कर सरसिजै पुस्तकं शंखचक्रे बिभ्रत भिन्न स्फटिक रुचिरे पुंडरीके निषण अम्लान श्री रमृत विशदेरनिषभ प्लावयन्माम आविर्भूया तनघ महिमा मानसे वागधीश कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुख पटले सम्बद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुख पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। अद्य वामदेवाद्यद्यौ इत्यारभ्य कस्येत् इति सूत्रपर्यन्तं व्याख्यानं भविष्यति। यथा भवन्तः जानन्त्येव पूर्वं काशिका दृष्ट्या विचारः भवति, अनन्तरं भाष्यदृष्ट्या विचारः क्रियते। साम्प्रतं प्रथमं सूत्रं यद्वर्तते तदस्ति वामदेवाद्यद्यौ। वामदेवाद्यद्यौ इति सूत्रे काशिकाग्रन्थे कीदृशः विचारः इति पूर्वम् उच्यते, अनन्तरं भाष्यदृष्ट्या विचारः भवति। वामदेवाद्यद्यौ इति सूत्रं कथयति वामदेवशब्दात् तृतीयासमर्थात् दृष्टं साम इत्येतस्मिन् अर्थे द्यत् द्य इत्येतौ प्रत्ययौ भवतः। अणोपवादः वामदेवेन दृष्टं साम वामदेव्यं साम तित्करणं स्वरार्थम्। अर्थात् अत्र तृतीयान्तात् वामदेवशब्दात् दृष्टं साम इत्येतस्मिन् अर्थे यत् प्रत्ययः द्य प्रत्ययः इति द्वौ प्रत्ययौ भवतः। अत्र एतौ प्रत्ययौ अणप्रत्ययम् अवादत्वात् प्रवाद्य भवतः। तत्र ड्यत् प्रत्ययः यः वर्तते ढ्य प्रत्ययः यः वर्तते तत्र कस्यापि एकस्य विधाने सति वामदेव्यं साम इत्येव रूपं सिद्ध्यति। तर्हि अत्र प्रत्ययद्वयस्य विधानस्य किं फलम् इति जिज्ञासायाम् उच्यते तित्करणं स्वरार्थं। ड्यत् इत्यत्र यः तकारः इति संज्ञकः कृतः वर्तते तेन तित् स्वरितम् इति सूत्रेण यः ड्य प्रत्ययः ड्यत् प्रत्ययः भवति सः स्वरितः भवति। अथ च यः केवलं ड्य प्रत्ययः सः उदात्तः केवलः भवति, प्रत्ययः अद्युदात्तः इति नियमः। एवं रूपेण स्वरे भेदः भवति यत् प्रत्यये व्य प्रत्यय, अत एव अत्र एकस्मिन् प्रत्यये तित्करणं वर्तते एकस्मिन् प्रत्यये न वर्तते। अत्र प्रश्नः भवति अत्र टित्करणं किमर्थम् अस्ति? यत् व्य इत्यत्र उभयत्र आदौ ढकारः इति संज्ञकः वर्तते, तत्करणस्य का आवश्यकता? दित्करणं किमर्थं ययतोश्चातदर्थे इति नयः उत्तरस्य अन्तः उदात्तात् उदात्तत्वे विधीयमाने अनयोः ग्रहणं मापु। तात्पर्यमिदमस्ति चेत् अत्र द्यत् द्या इत्येवं प्रत्यययोः स्वरूपं न स्यात् तर्हि का हानिः इति प्रश्नः भवति इति यथा अत्र तित्करणं किमर्थम् इत्येवं रूपेण अत्र प्रश्नः
ग्रंथकारेण कृतः वर्तते। तत्र कः हेतुः अत्र डित्करणस्य इति विषये अत्र चिन्तनं भवति। तत्र एतस्मिन् विषये ग्रंथकारः कथयति यत् अत्र यः दोषः स अस्ति अत्र ययतोश्चातदर्थे इति सूत्रेणापि अत्र ग्रहणं स्यात्। यतो डकारः स्यात् तर्हि यत् यत् तत् यद् यद् यौ इति प्रत्ययस्य स्वरूपं स्यात्। वामदेवात् वामदेवात् ययत् यद् यौ इति स्यात्। तेन किं स्यात् ययतोश्चातदर्थे इति यत् सूत्रं वर्तते स्वरविधायकं तेन अत्र स्वरव्यवस्था स्यात्। यतो हि अत्र ययतोश्चातदर्थे इति सूत्रं वक्ति ययतौ यौ तद्धितौ तदन्तस्य उत्तरपदस्य नयः गुणप्रतिषेधविषयात् पदस्यान्तः उदात्तः। अत्र प्रयोगोऽपि दत्तः वर्तते पाशानां समूहः पाश्याः न पाश्या इति अपाश्या अदन्त्यम् अपाश्या अदन्त्यम् इत्युदाहरणं तत्र दत्तं वर्तते। अत्रापि तत्र दोषः स्यात् यतोश्चातदर्थे इत्यत्र नयः उत्तरस्य अन्तः उदात्तत्वे विधाय विधीयमाने अनयोः ग्रहणं मा भूत् इति काशिकाकारः वदति। अर्थात् यदा यत्र वामदेवाड्यड्यौ इति सूत्रेण वामदेवशब्दात् यदा ड्यौ यौ प्रत्ययः स्यात् तदापि वामदेव्यम् इति रूपं स्यात्। किन्तु अवामदेव्यम् इत्यवस्थायां यतोश्चातदर्थे इति सूत्रेण यः यकारः सः अन्तोदात्तः स्यात् अनेन सूत्रेण। इष्यते अत्र सः उदात्तः तत्र स्वरितः स्यात् इति कृत्वा अत्र दोषः। अनुनासिकग्रहणं परिभाषया एकानुबन्धग्रहणपरिभाषा च अनयोः निवृत्तिः क्रियते। अननुबन्धग्रहण ग्रहणपरिभाषया तत्र यदा डित्करणं क्रियते तर्हि कथं न स्यात्। तो सानुबन्धकस्य ग्रहणे नानुबन्धकस्य ग्रहणम् इति परिभाषा वर्तते। अनुबन्धग्रहणपरिभाषया एकानुबन्धग्रहणपरिभाषया च अनयोः निवृत्तिर्भवति। अर्थात् तत्र ययतोः इति सूत्रेण यतोश्चातदर्थे इति सूत्रेण ड्यौ प्रत्यययोः ग्रहणं न भवति अवामदेव्यम् इत्यत्र दोषः न जायते इति तत्र अयम् अत्र विचारः सञ्जातः। सिद्धे यस्येति रूपेण किमर्थं ययतौ द्वितौ ग्रहणं मा तदर्थे भूत् वामदेव्यस्य न्यायस्वरे इति कारिका। एषा कारिका भाष्यकारिका भाष्ये विषयवागता भाष्यग्रन्थाध्ययनसमये एतस्याः कारिकायाः अध्ययनं भवन्तः करिष्यन्ति। अत्र सिद्धे यतो हि वामदेवशब्दात् यदा द्यत प्रत्यय भवति तर्हि भसंज्ञायां जातायां यस्येति यकारस्य लोपे सति अत्र अथवा डित्वात् अत्र भस्यापि टेर्लोपे सति भस्संज्ञा तदापि भवत्येव तर्हि अत्र टिलोपः स्यात् वामदेव्यम् इति रूपं स्यादेत। यौ प्रत्ययः क्रियते यत् प्रत्ययः क्रियते तदापि यकारादि यकारादि अजादे तद्धिते परे तत्र पूर्वस्य भसंज्ञायाः सत्त्वात् यजिवम् इति सूत्रेण अत्र यस्येति चित्यकारलोपे सति अत्र वामदेव्यम् इति रूपं स्यादेव विदकरणं व्यर्थम् इति शङ्कितं तदा उच्यते अदर्थ अतदर्थ विषये अत्र ग्रहणं मा अतदर्थे भूत् अतदर्थे अतदर्थ विषये तदर्थ भिन्न विषये यत्र य यत् प्रत्ययः तत्र न विषये यतोश्चातदर्थ इति सूत्रेण
तत्रान्तोदात्तता न भवेत् इति कृत्वा अत्र डित्करणं कृतम् इत्थम् एतस्य व्याख्यानम् अत्र विहितं वर्तते। अधुना वयं भाष्यग्रन्थं पश्यामः। एतदेव व्याख्यानम् अत्र वर्तते काशिकाग्रन्थे एतस्य सूत्रस्य। किमर्थः डकारः? अत्र अयम् विचारः पूर्वं समागतः भाष्यग्रन्थे। वामदेव ड्यौ इत्यत्र ड्यत ड्यौ प्रत्यये प्रत्यययोः अत्र डकारः यः अनुबन्धः वर्तते तस्य किं प्रयोजनम् इति प्रश्नः। उच्यते डितीति लोपो यथा स्यात् तथा टेः सूत्रेण अत्र लोपः डिति भाष्ये टेर् लोपः अत्र लोपः स्यात् तदर्थम् अत्र उच्यते नैतदस्ति प्रयोजनम्। एतत् प्रयोजनं नास्ति यस्येति लोपेनापि एतत् सिद्धम् तदा उच्यते एवं तर्हि सिद्धे सति यत् ययतौ डितौ करोति तद्ज्ञाप्यति आचार्याः भवतः एते परिभाषे एते परिभाषे भवति केचते परिभाषे भवतः अननुबन्धग्रहणे न सानुबन्धकस्य ग्रहणम् अननुबन्धग्रहणे सानुबन्धकस्य ग्रहणं न भवति। अपरा परिभाषा भवति तदनुबन्धग्रहणे न अतदनुबन्धकस्य ग्रहणम् तत् अनुबन्धग्रहणे न अतदनुबन्धकस्य ग्रहणम्। अत्र किमस्ति यतोश्च तदर्थे सूत्रेण अननुबन्धकस्य ग्रहणं यकारस्य यत् इत्यस्य भवति तेन सानुबन्धकस्य ड्य ड्यत् ड्य इत्यनयोः ग्रहणं न भवति एवं तदनुबन्धकग्रहणे न अतदनुबन्धकस्य ग्रहणम्। अत्र डकारानुबन्धग्रहणे तत्र डकारानुबन्ध विरहितस्य यतोरपि ग्रहणं न भवति तात्पर्यम् अस्ति। अत्र प्रश्नः भवति किमेतस्य ज्ञापने प्रयोजनम् अनयोः परिभाषयोः ज्ञापने प्रयोजनं किं भवति? तदा उच्यते अवामदेव्यम् इत्येतत् सिद्धं भवति। अवामदेव्यम् इति सिद्धम् इत्यस्य किं तात्पर्यम्? अर्थात् अवामदेव्यम् इत्यत्र यः तत्र यकारघटकः अकारः यत प्रत्ययान्तः तस्य अत्र उदात्तत्वं भवति अपि स्वरितत्वमेव भवति स्वरितमिति सूत्रेण अतः अत्र दोषः न भवति। अत एव अत्र एषा तत्र अयं वार्तिकविशेषः वर्तते सिद्धे यस्येति लोपेन किमर्थं यतौ डितौ ग्रहणं मातदर्थे भू वामदेवस्य नयस्वरे इत्यस्य व्याख्यानं पूर्वं भवति अधुनापि तथैव उच्यते। अत्र यकार ययतौ इति करणेपि वामदेव्यम् इत्यस्य सिद्धिः स्यात्। अत्र यत् डकार अत्र अनुबन्धग्रहणं कृतं वर्तते तर्हि अतदर्थविषये वामदेवनयस्वरविधानसमये वामदेव्यस्य इत्यत्र उदात्तं न स्यात् स्वरितत्वमेव स्यात्। एतदर्थम् अत्र सूत्रे डितकरणम् आवश्यकम्। अत्र एतस्मिन् विषये कैयटः अपि तथैव व्याख्यातः कथयति अव्ययपूर्वपदप्रकृतिस्वरेण आद्युदात्तत्वम् अत्र स्यात् अन्यथा यतोश्चातदर्थे इत्यनेन अन्तोदात्तत्वं स्यात्। तत्र आद्युदात्तपूर्व अव्ययपूर्वपदप्रकृतिस्वरेण अत्र आद्युदात्तत्वं भवति अन्यथा यतोश्चादित्येन अन्तोदात्तता स्यात् इति अयं स्वरभेदः। अतदर्थग्रहणेन सूत्रं लक्ष्यते नयस्वर इत्यस्य नयाश्रये अन्तोदात्तत्वे विधीयमाने अत्र तादृशं स्वरं तत्र न तादृशस्वर न सम्पद्येत एतदर्थम् अत्र तथा विचारः अत्र विहितः। एवम् एतस्य सूत्रस्य व्याख्यानं भवति भाष्यदृष्ट्या। अधुना अपरं सूत्रं वर्तते परिवृतो रथः। परिवृतो रथः इति सूत्रस्य व्याख्यानं विदधन्
अत्र काशिककारः कथयति तेनेति तृतीया समर्थात् परिवृतः इत्येतस्मिन् अर्थे यथा विहितं प्रत्ययो भवति योऽसौ परिवो रथश्चेत् स भवति वस्त्रेण परिवृतो रथः वस्त्रो रथः कम्बलेन परिवृतो रथः काम्बलः रथः चर्मणा परिवृतः रथः चार्मणः रथः एवम् एतत्र एते प्रयोगाः अत्र दत्ताः सन्ति। अत्र येन शब्देन प्रत्ययः भवति स शब्दः तृतीयान्तः स्यात्। यदा अत्र प्रयोगः दत्तः आसीत् वस्त्रेण परिवृतः, परिवृतः इति अर्थनिर्देशः, वस्त्रेण परिवृतः आच्छादितः इत्यर्थः, वस्त्रो रथः काम्बलो रथः चार्मणो रथः एवं रूपेण वस्त्रेण परिवृतः इत्यत्र वस्त्रशब्दात् अत्र अणिसति वस्त्रः इति भवति, एवं कम्बलेन परिवृतः इति कम्बलशब्देनापि तत्र परिवृतः इत्यर्थे अत्र अण् प्रत्यये सति काम्बलः इति भवति, एवं चर्मणा परिवृतो रथः इति चर्मणशब्दात् तत्र अण् प्रत्ययः भवति तेन चर्मणः इति रूपं निष्पद्यते। अत्र प्रश्नः रथः परिवृतो रथः अत्र यः परिवृतः भवेत् स्वरथः भवेत् इति रथ इत्यस्य कथनस्य का आवश्यकः। तदा उच्यते अत्र वस्त्रेण परिवृतः कायः, अत्र काय इत्यस्यापि स्यात् तन्न भवेत् समन्ताद्वेषितः परिवृतः उच्यते। अत्र परिवृतशब्दस्य तात्पर्यं किं भवति? समन्तात् असमन्तात् तत्र वेष्टितः, समन्ताद्वेषितः पुरस्ताद्वेषितः इत्यर्थः परिवृतः उच्यते। यस्य न कश्चित् अवयः वस्त्राभिर्वेष्टितः तत्र न भवति, यस्य न कश्चित् अवयः तत्र परिसमन्तात् तथा सर्वतः क्षमतां सर्वतः परिवेष्टितः भवेत्, न कुत्र न कश्चन तस्य अवयवः अवेष्टितः, यस्य न कश्चित् अवयः वस्त्राभिर्वेष्टितः तत्र न भवति। अत्र एवं उक्तः कश्चित् अवयवः यः वस्त्राभिर्वेष्टितः नास्ति तत्र अयं प्रयोगः न भवति, सर्वतः तथा वेष्टितस्य तेनेन छात्रैः परिवृतो रथः इत्यत्र न भवति, अत्र वेष्टनं न भवतु मार्गे छात्राः तत्र तस्य रथस्य सर्वतः वर्तन्ते किन्तु तर्हि परिवेष्टनं न भवति। अत्र अत्र परिवृता इत्यस्य तात्पर्यं वस्त्राभिवेष्टितः वेष्टितः भवेत् स रथः, कश्चन अवयवः तस्य वस्त्राभिः तत्र हीनः न स्यात्, तस्य विषये अयं प्रयोगः भवति इति अत्र व्याख्यानम् एतस्य सूत्रस्य वर्तते। भाष्यकारः अत्र कथं विचारयति पश्यामस्तावत्, परिवृतो रथः इति चेद् एकान्तग्रहणम् इति प्रथमं वार्तिकम् एतस्मिन् सूत्रे वर्तते भाष्ये। परिवृतो रथः इत्यत्र यत्तत् एकान्तग्रहणं कर्तव्यम्, येन परिवृतो रथः रथैकान्तश्चेत् स भवतीति वक्तव्यम्, येन परिवृतो रथः रथैकान्तश्चेत् स भवति, रथैकान्त इत्यत्र रथस्य चर्मवस्त्रादयः अवयवः तद्वाचिभ्यः एव प्रत्ययः भवन्ति अन्येभ्यः न भवति इत्यर्थः। अर्थात् तेनैव येन तत्र तस्य वेषणं सम्यक्तया भवितुम् अर्हति तद्वाचकात् प्रातिपदिकादेव परिवृतः रथः इत्यर्थे तत्र अणप्रत्ययः भवति अन्यसमासशब्दात् न भवति इत्यर्थः। येन परिवृतो रथः रथैकान्तश्चेत् स भवति इति वक्तव्यं, तेन किं भवति? इयम् आभूत् पुत्रैः परिवृतो रथः छात्रैः परिवृतो रथः अत्र न भवति। प्रश्नः भवति तत्र, तत्र प्रश्नः किम्? तत्र परिवृतो रथः इत्यत्र एकांत परिवृतो रथः इति सूत्रं स्यात्। सूत्रस्य तात्पर्यम् इत्थं करणीयं वा? तदा उच्यते एवं न, न वक्तव्यम्। असमान न भवति पुत्रैः परिवृतो रथः छात्रैः परिवृतः रथः इत्यत्र अनभिधानात्, अत्र अभिधानं नास्ति। अभिधानं नाम
तेन रूपेण शिष्ट ही शब्द प्रयोग तेन रूपेण शिष्ट ही तादृश शब्द प्रयोग तदेव अनभिधानं भवति शिष्टैः यस्य शब्दस्य यस्मिन् अर्थे प्रयोगः क्रियते स एव शब्दः तादृशः भवति यस्य अभिधानं सम्मन्यते एवं रूपेण अत्र कथितं कथनं वर्तते अनभिधानात् पौत्रो रथः छात्रो रथः एवं कुत्रापि तथा व्यवहारः न दृश्यते अतः एवं भूतः शब्दः यः भवति येन कस्यचित् परिवेषणं भवितुमर्हेत् अत्र रथस्य परिवेषणं सम्भवं तादृशाः ये शब्दाः वस्त्रशब्दः कम्बलशब्दः चर्मशब्दः तेभ्य एव शब्देभ्यः वस्त्रेण परिवृतः रथः कम्बलेन परिवृतः रथः चर्मणा परिवृतः रथः तेन तत्र भवति चार्मणो रथः वास्त्रो रथः काम्बलो रथः एव रूपेण प्रयोगाः भवन्ति किन्तु छात्रो रथः पौत्रो रथः एवं प्रयोगः न भवति कथं तेषाम् अनभिधानात् अत्र अनभिधानादेव एतेषां तत्र वारणं भवति सम्यक् वेष्टनं तात्पर्यम् एवं भवति रथपरिवेष्टनसामर्थ्यवतः शब्दादेव तत् कार्यं भवति विधानात् अभिधानात् इति वक्तुं शक्यते अन्येभ्यः शब्देभ्यः अनभिधानात् न भवितुमर्हति इति वक्तुं शक्यते इत्थम् एतत् सूत्रस्य व्याख्यानमत्र जायते अग्रे तावत् सूत्रं वर्तते पाण्डुकम्बलादिनिः अत्र पाण्डुकम्बलादिनिः यत् सूत्रं वर्तते तस्य तात्पर्यं पूर्वं काशिकाकारः वदति पाण्डुकम्बं कम्बलशब्दात् तृतीयासमर्थात् परिवृतो रथः इत्येतस्मिन्नर्थे इनिः प्रत्ययः भवति अणोपवादः तथा पाण्डुशब्दात् कम्बलशब्दात् तत्र तृतीयान्तात् पाण्डुशब्दात् कम्बलशब्दात् परिवृतो रथः इत्येतस्मिन्नेव अर्थे इनिः प्रत्ययस्य इनिः प्रत्ययः भवति या इनि प्रत्ययस्य विधानं भवति अयम् इनि प्रत्ययः अण प्रत्ययस्य अपवादः यः अण प्रत्ययः परिवृतो रथः इति सूत्रेण प्राप्तः आसीत् तस्य अपवादः भवति एतत् सूत्रं येन अत्र पाण्डुकम्बली पाण्डुकम्बलिनौ पाण्डुकम्बल इति शब्दः पाण्डुकम्बलेन परिवृतो रथः इति विग्रहः पाण्डुकम्बलेन परिवृतो रथः इति विग्रहे पाण्डुकम्बलशब्दात् अनेन सूत्रेण यदा इनि प्रत्ययः भवति तदा प्रसंज्ञायां जातायां यस्येति चेत् सूत्रेण कम्बल इत्यत्र लकारघटकस्य अकारस्य लोपे वर्णसम्मेलने स्वाधिकारे च कृते सति पाण्डुकम्बली पाण्डु तत्र द्विवचने पाण्डुकम्बलिनौ बहुवचने पाण्डु कम्बलिनः अत्र पाण्डुकम्बलशब्दः कस्य वाचकः इति तत्र प्रश्नः भवति तु पाण्डुकम्बलशब्दः राजास्तरणस्य वर्णकम्बलस्य वाचकः पाण्डुकम्बलशब्दः तत्र राजास्तरणस्य राजास्तरणं यद्भवति राज्ञः अस्तरणं राजस्तरणं तादृशवर्णकम्बलस्य अथवा चित्रविचित्रकम्बलस्य वाचकः भवति अत्र मर्थद्वितीये नैव सिद्धे वचनम् अणः निवृत्त्यर्थम् तत्र उच्यते अत्र एतत् सूत्रस्य का आवश्यकता अत्र पाण्डुकम्बलः अस्ति अस्य या अस्ति अस्मिन् इति विग्रहे अत इनि ठनौ इति सूत्रेण इनि प्रत्यये कृते सति पाण्डुकम्बली रथः पाण्डुकम्बलिनौ रथौ पाण्डुकम्बलिनः रथाः इति प्रयोगस्य सिद्धिः स्वतः स्यात्
पुनः अत्र पांडुकम्बला दिनेहिति सूत्रस्य कावश्यकता वर्तते। उच्यते मत्पर्थीये नैव सिद्धे वचनम् अणः निवृत्त्य रथाम् परिवृतो रथा इति सूत्रेण अत्र अण प्रत्ययः न स्यात् एतदर्थम् एतत् सूत्रम् अत्र विहितं वर्तते इति एतस्य तात्पर्यम्। साम्प्रतं तावत् वयम् भाष्यदृष्ट्या विचारयामः एतत् सूत्रम्। अत्र एतस्य प्रत्याख्यानमेव अत्र कथितं वर्तते। अयथ योगः शक्यो अवक्तुम्, एतस्य योगस्य अर्थात् सूत्रस्य आवश्यकता नास्ति। कथं पाण्डुकम्बली पाण्डुकम्बलिनो पाण्डुकम्बलिनः इत्यस्य सिद्धिः स्यात्? उच्यते इनिना एतत् मत्वर्थीयेन सिद्धम्, अर्थात् अत इनि ठनौ इति सूत्रेण इनि प्रत्यये कृते सत्येव सिद्धं स्यात्। पाण्डुकम्बलः अस्य अस्तीति इति विग्रहे एव पाण्डुकम्बली इति शब्दः सिद्धः स्यात्। इनि प्रत्ययस्य अत्र आवश्यकता तत्र करणाय पृथक्तया पाण्डुकम्बलादिनिः इति सूत्रस्य आवश्यकता नास्ति। तत्र प्रश्नः भवति, यतो हि काशिकाकारेण उक्तम् अणप्रत्ययबाधनार्थम् एतत् सूत्रं कृतं वर्तते, किन्तु भाष्यकारः एतस्य सूत्रस्य प्रत्याख्यानं विदधाति। प्रत्याख्यानं कथं भवितुमर्हेत्? अत्र पाण्डुकमलादिनिः इति सूत्रं न स्यात्, तर्हि अत इनिठनौ इति सूत्रेण प्राप्तः यः तत्र इनि प्रत्ययः तस्य बाधा स्यात् परिवृतोऽर्था इति सूत्रेण। एतदर्थम् एतत् सूत्रम् आवश्यकं यथा तत्र काशिकाकारेण प्रतिपादितम्। तद्विषये अत्र प्रदीपकारः व्याख्याने कथयति, अण तु अनभिधानात् न भवति तद्बाधार्थमपि इदं न वाच्यम् इति भावः, अर्थात् अण प्रत्ययः अत्र न भवति तद्बाधनार्थम् एतत् सूत्रस्य आवश्यकता नास्ति। एतस्य समर्थनम् उद्योतकारोऽपि कथयति, किन्तु साम्प्रतं विचारयामः एतस्मिन् सूत्रविषये। यदि भाष्यकारः एतस्य सूत्रस्य प्रत्याख्यानं विदधाति तद्रीत्या प्रत्याख्यानं भवत्यपि, किन्तु सूत्रकारः किं विचार्य एतत् सूत्रं तत्र रचितवान् एतस्य विषये विचारणीयं भवति। परिवृतो रथः इत्यस्मिन्नेव अर्थे भवति। परिवृतो रथः इति सूत्रेण अत्र अणप्रत्ययः भवति, तत्र अणप्रत्ययः न स्यात् इनि प्रत्ययः स्यात्। एतदर्थं पाण्डुकमलादिनिः इति सूत्रम् अत्र उपदिष्टं भगवता सूत्रकारेण। तत्र भाष्यकारः एतस्य प्रत्याख्यम् अत इनि ठनौ इति सूत्रेण इनि प्रत्ययं विधाय विदधाति। तस्य मुख्यं तात्पर्यं किम् आयाति इति प्रश्नः भवति। वस्तुतः विचारप्रसङ्गे इदमायाति यत् परिवृतो रथः इति यः अर्थः अत्र पाण्डुकम्बली इति शब्दात् निष्पद्यते, सः अत इनिठनौ इति सूत्रेण विहिते सति फलितार्थत्वेन आयाति, शब्दार्थत्वेन न आयाति। अत्र पाण्डुकम्बलः अस्ति अस्मिन्, सः पाण्डु तत्र पाण्डुकम्बलः तस्मिन् रथे केवलं सामान्येन स्थापितः वर्तते, परिवृतकृतो वा वर्तते। यः तं कम्बलम् आदाय कश्चन तत्र आरूढः वर्तते वा, एतेषाम् अर्थानां प्रसङ्गे निश्चयेन एतत् न वक्तुं शक्यते यत् परिवृतः एव भवति कम्बलेन सह रथः। फलतः तस्य अर्थस्य सम्यक् प्रतीयते रभावात् तदर्थप्राप्तये उपस्थितत्वात् अणप्रत्ययबाधनार्थं च पाण्डुकमलादिनिः इति सूत्रं पृथक्तया भगवता पाणिनिना कृतं वर्तते इति वक्तुं शक्यते।
तत्र लाघव प्रियः भाष्यकारः स कथयति फलितार्थतया तत्र कम्बलः तत्र निष्प्रयोजनतस्थापितः न स्यात् तस्य मुख्यं प्रयोजनम् एतदेव भवितुमर्हेति यत् तेन परिवृतः रथः स्यात् अतः फलितार्थः परिवृतोऽपि तथा तत्र सार्थः तत्र प्रतीतः भवेत् अतः तद्दृष्ट्या एतस्य सूत्रस्य प्रत्याख्यानं भवितुमर्हति किन्तु स एव अर्थः तत्र प्रतीतः स्यात् अन्य अर्थः प्रतीतः न स्यात् इति दृढतया न वक्तुं शक्यते फलतः परिवृतोर् तत्र पाण्डुकम्बली इति शब्दात् पाण्डुकम्बलेन परिवृतो रथः इत्येतस्यैव अर्थस्य प्राप्तये पाण्डुकम्बलादिनिः इति सूत्रं पृथक्तया स्वीकरणीयमेव इति अस्माकं विचारः अस्तु तावत् अग्रे तावत् सूत्रं वर्तते कौमारापूर्ववचने तो कौमारापूर्ववचने इति सूत्रविषये काशिकाकारः वदति यत् कौमार इत्येतत् अण प्रत्ययान्तं निपात्यते अपूर्ववचने अत्र अपूर्ववचने अपूर्वचने नाम तत्र तस्मिन् अर्थे अपूर्वतया व्यवहाराय निपातनात् अण प्रत्ययान्तः कौमार इति शब्दः निषपद्यते इति सूत्रस्य तात्पर्यं वर्तते कौमारापूर्ववचन इत्यस्मात् सूत्रात् प्राक् तत्र द्वैपवैयाघ्रादञ् इति सूत्रात् अञ् प्रत्ययः भवति अत्र कौमार इति शब्दः अत्र यः निपातितः भवति सः कस्मिन् अर्थे निपातितः भवति इति तावत् विचारणीयः विषयः अत्र उच्यते पाणिग्रहणस्य अपूर्ववचनम् अत्र अपूर्ववचनं वर्तते पाणिग्रहणस्य अपूर्ववचनम् उभयतः स्त्रियाम् अपूर्वत्वे निपातनमेतत् उभयतः स्त्रियाम् अपूर्वत्वे निपातनमेतत् तत्र सर्वथा तत्र अपूर्वशब्दः स्त्रियां साम्यरूपेण वर्तते तर्हि अत्र पुरुषविषये कौमार इति शब्दस्य स्वरूपम् आयाति पाणिग्रहणस्य अपूर्वचनं पाणिग्रहणस्य अपूर्वचनं भवति वयता स्त्रियां अपूर्वत्वे निपातनमेतत् अपूर्वपतिं कुमारीं पतिः उपपन्नः कौमारः पतिः अपूर्वपतिं कुमारीं यस्य कश्चन पूर्वं त अपूर्वः तत्र न पूर्वः पतिः अस्याः न पूर्वः पूर्वं पतिः अस्याः इति अपूर्वपतिः कुमारी ताम् अपूर्वपतिं कुमारीं पतिः उत्पन्नः यः सः कौमारः पतिः भवति अत्र कुमारी शब्दात् द्वितीया समर्थात् उपयन्तरि अत्र प्रत्ययः वर्तते तेन अपूर्वपतिः कुमारी पति उपपति पतिम् उपपन्न अर्थात् पतिं प्राप्तवती या कुमारी कौमारी भार्या इत्यपि भवति तो एवं रूपेण अत्र प्रथमान्तादेश स्वार्थे अत्र प्रत्ययः अपूर्वत्वे द्वेते कुमार शब्दात् अत्र प्रत्ययः भवति तेन कौमारः इति शब्दः निष्पद्यते तत्रैव अणप्रत्ययस सत्त्वात् अत्र ङीभ् प्रत्यये कृते सति अत्र कुमारी इति भवति तो अपूर्व कौमारापूर्वचने कुमार्या अण विधीयते अण प्रत्ययः भवति अत्र अपूर्वत्वं यदा तस्याः कुमार्यां भवतीति वा अपूर्वत्वं यदा तस्याः कुमार्यां भवति कुमार्याः भवः कौमारः पतिः कौमार्याः भवः कौमार्यां भवः कौमारः पतिः भवति तस्य स्त्री कौमारी भार्या एवं रूपेण एतस्य विषय विचारः तत्र काशिका ग्रन्थे अत्र भवति अत्र अपूर्वपति इत्यस्य अर्थः न विद्यते पूर्वं पति यस्याः इति अपूर्वपति इति सूत्रं तस्य स्वरूपं तस्य भवति तस्याः भवति तस्याः कुमार्यायाः
एवं अर्थात एक एवं दृष्ट्या अत्र पारिभाषिकः तु वक्तुं शक्यते किन्तु अवस्था विशेष विषये एव अत्र कुमारी इति शब्दस्य कौमारः इति शब्दस्य प्रयोगः भवति इत्येतद् वक्तुं शक्यते। अग्रे तावत् भाष्ये एतस्य सूत्रस्य विषये कीदृशः विचारः आयात् तदा वक्तुं उच्यते। कौमारा पूर्वचन इति उभयतः स्त्रिया अपूर्वत्वे कौमारा पूर्वचने इति उभयतः तत्र स्त्रिया अपूर्व स्त्रिया अपूर्वत्वे भवति कौमारा पूर्वचने इत्यत्र उभयतः स्त्रिया अपूर्वत्वम् इति वक्तव्यम् अपूर्वत्व इति वक्तव्यम् अपूर्वपतिं कुमारी उत्पन्नः अपूर्वपति न विद्यते पूर्वं पतिः अस्याः इति अपूर्वपतिः ताम अपूर्वपतिं कुमारीं उत्पन्नः प्राप्तः यः एवं भूतः कश्चन पुरुष विशेषः स कौमारः कथ्यते कौमारः भर्ता इति एतदेव तत्र काशिका ग्रन्थे तत्र व्याख्यानं जातं। कुमारी अपूर्वपतिः भवति अब कुमारी अपूर्वपति कुमारी अपूर्वपतिः पतिम् उत्पन्ना या वर्तते सा कौमारी भार्या इत्यपि तत्र प्रयोगः जायते। कौमारा पूर्वजने कुमार्या अणविधीयते पूर्वं यदा तस्याः कुमार्यां भवति इति वा इति कारिकापि एतद् विषयिणी एव अत्र समागता वर्तते अथवा कुमार्यां भवः कौमारः इत्यपि कुमार्यां भवः कौमारः यद्येवं कुमारी भार्या इति न सिद्ध्ये अतः कुमारी अपूर्वपतिः तो अब कुमारी अपूर्वपतिः पति मन्ना कौमारी भार्यः इत्येव वक्तुं शक्यते इति भाष्यकारः अत्र कथयति। अत्र एतस्य भाष्यग्रन्थस्य व्याख्याने कैयटः किं प्रतिपादयति तावत् कैयटग्रन्थं वयं विलोकयामः। अत्र उभयतः इति प्रतीकमादाय अत्र कथयति कैयटः उभयस्मिन् इति उभयतः सर्वव्यस्तसी अत्र सप्तम्यर्थे तसी प्रत्यय वर्तते। यदि कौमारी इति स्त्रियां प्रयोगः अथ कौमारः पतिः इति पुंस अर्थात अत्र उभयत्र इत्यस्य विषये वर्तते उभयतः अर्थात उभय विषये स्त्री विषयेऽपि इति कौमार इति शब्दस्य प्रयोगः भवति पुरुष विषयेऽपि अत्र कौमार इति शब्दस्य प्रयोगः भवति कौमारी भार्या इत्यपि भवति कौमारः पतिः इत्यपि भवति इति उभयतः इत्यस्य तात्पर्यम् यदि कौमारी इति स्त्रियां प्रयोगः अथ कौमारः पतिः इति पुंसि प्रयोगः उभयत्रापि स्त्रियाः पाणिग्रहणस्य अपूर्वत्वे प्रयोगः कार्यः इत्यस्य तात्पर्यं वर्तते। एवं एतच्च निपातनसामर्थ्यात् एव लभ्यम् इति वार्तिककारेण अत्र प्रकाशितम्। अपूर्वपतिः इत्यस्य किं तात्पर्यं भवति अविद्यमानः पूर्वः पतिः यस्याः सा अपूर्वपतिः ताम अपूर्वपतिम् इति तस्य तात्पर्यम्। द्वितीया समर्थात् कुमारी शब्दात् उपयन्तरि अत्र अण प्रत्ययः भवति स्त्रियां तु स्वार्थे प्रत्ययः भवति तेन कौमारी कौमार्यां भव कौमारी इति कौमार्यां भव इति विषये तत्र इयत् स्वरूपं वर्तते तत्र कुमारी इति तु भवितुमर्हति कौमारः इत्यपि स्यात् किन्तु कौमारी भार्या इति प्रयोगस्य न स्यात् अतः तत्र अपूर्वपतिः कुमारी अपूर्वपतिं कुमारी उत्पन्नः कौमारः भर्ता कौमारी स्त्री कौमारी भार्या इति यः प्रयोगः अत्र कृतः वर्तते स एव शोभनः तदर्थम् अत्र कौमारा पूर्वचने इति प्रयोगः अत्र वक्तुं शक्यते। अग्रे तावत् भाष्यकारः अत्र व्याख्यानप्रसङ्गे पूर्वम् एतद् वार्तिकम् उपस्थापयति पुंयोगात् स्त्र्यभिधानम् पुंयोगात् स्त्र्यभिधानम् भवति पुंयोगात् स्त्र्यभिधानम् भविष्यति कौमारस्य भार्या कौमारी अर्थात् कुमार्यां भवः कौमारः एवं स्यात् परन्तु कुमारी भार्या कथं सद्यात् तथा उच्यते पुंयोगात् अर्थात् कौमारस्य भार्या कौमारी भार्या इति भवितुमर्हति अर्थात् पुंयोगादाख्यायम् इति सूत्रेण अत्र तत्र स्त्री प्रत्यये सति
अत्र कौमारी इति भवति एवं रूपेण कौमारी भार्या इति भवतु अर्हति एवं रूपेण एतस्यापि व्याख्यानम् अत्र कृतं वर्तते। अतएव अत्र प्रदीपकारः कथयति प्रत्यासत्या यैव तस्य कौमारी व्यपदेश निबंधनम् सैव अवधीयते नान्या अर्थात उपस्थितत्वात् प्रत्यासत्या नाम उपस्थितत्वात् अर्थात सूत्रारंभ सामर्थ्यात् यद आवश्यकम् तेन रूपेण अत्र करणीयम् अत्र भवार्थमादाय अतिप्रसंगः अत्र दुर्वारः स्यात् फलतः अत्र तादृशः प्रयोग न करणीयः अपितु अपूर्वचने अपूर्वपतिम् कुमारी उत्पन्नः कौमारः भरतः कुमारी कौमारी स्त्री कुमारी अपूर्वपतिः पतिम् उत्पन्ना कौमारी भार्या एवं रूपेण प्रयोगः अपूर्ववचन विषये प्रयोगसिद्धये अत्र कौमारः पूर्वचने इति सूत्रम् करणीयम् एवं रूपेण एतस्य व्याख्यानम् अत्र सम्यक्तया भवता भाष्यकारेण एतस्य विषये अत्र विचारितवान्। अग्रे तावत् सूत्रम् वर्तते सास्मिन् पौरुणमासीति सास्मिन् पौरुणमासीति इति यत् सूत्रम् वर्तते तस्य विषये भूयान् तत्र विचारः काशिकाग्रन्थे वर्तते पूर्वं काशिकादृष्ट्या अनन्तरं भाष्यदृष्ट्या अत्र विचारः भवति। अत्र उच्यते भाष्य अत्र काशिकाकारेण सास्मिन् इत्यत्र सा इति यत् कथनं वर्तते तो सा इत्यनेन प्रथमा अत्र दृश्यते अर्थात् प्रथमान्तं यत् पदम् तत्र प्रथमासमर्थात् अस्मिन् इत्यर्थे अत्र सप्तम्यर्थे अत्र यथा विहितं प्रत्ययो भवति यत्यत् प्रथमासमर्थं पौर्णमासी चेत् भवति अत्र इति करणं कथं सास्मिन् पौर्णमासी इति संज्ञायां तो इति करणं ततश्चेद् विवक्षा भवति इति करणः ततश्चेद् पौर्णमासी इत्यस्य यत्र विवक्षा भवति संज्ञामिति समुदायोपाधि अर्थात् समुदाय तत्र प्रत्ययान्तः शब्दः तत्र संज्ञावाची भवेत् अर्थात् प्रत्ययान्तेन चेत् संज्ञा गम्यते इति तात्पर्यम्। अत्र पौर्णमासी इति संज्ञा कस्य भवति उच्यते मासार्ध मास संवत्सराणाम् एषा संज्ञा मासार्ध तो मास अर्धमास मासस्यापि संज्ञा भवति अर्धमासस्यापि संज्ञा भवति संवत्सरस्यापि संज्ञा एषा भवति मास अर्धमास संवत्सराणाम् एषा संज्ञा पौषी पौर्णमासी अस्मिन् पौषः मासः पौषः अर्धमासः पौषः संवत्सरः एवं प्रयोगः भवति एवम् अत्र एतस्य स्वरूपं कथं भवति संज्ञाविषये कीदृशः अत्र एतस्याः अत्र विग्रहः भवति शब्दविशेषे इति अत्र चिन्तनीयम्। एतस्मिन् विषये अत्र विचारः क्रियते अत्र विचार प्रसंगे तत्र इत्थम् आयाति यत् एतत् सूत्रं यद् वर्तते तत् कथयति वस्तुतः सामान्य रूपेण यत् अत्र पौषी पौर्णमासी अस्मिन् मासे पौषी पौर्णमासी अस्मिन् मासे इति
पौषः मासः इति तत्र प्रयोगः भवति पौषः मासः एवमेव पौषी पौर्णमासी अस्ति अस्मिन् अर्थमासे इति पौषः अर्थमासः एवमेव पौषी पौर्णमासी अस्मिन् संवत्सरे इति पौषः संवत्सरः एवं रूपेण एतेषां विग्रहाधिकार्यं भवति इति मुख्यं तात्पर्यम् एतस्य भवति अत्र पौषी इति शब्दात् एव अत्र अनेन सूत्रेण संज्ञाविषये अत्र यथा विहितम् अर्थात् अणादिप्रत्ययः भवन्ति तेन एतत् कार्यं सिद्ध्यति इह न भवति पौषी पौर्णमासी अस्मिन् दशरात्रे एव न भवति भृतकमासे एवमेतत् भृतकमासे च न भवति इति करणे शब्दस्य संज्ञा शब्दस्य तुल्यमेव फलं प्रयोगानुसरणम् इति करणस्य संज्ञाशब्द तुल्यमेव फलं प्रयोगानुसरणम् तत्र किमर्थं द्वयम् उपादीयते इति प्रश्नविषये उच्यते संज्ञाशब्देन तुल्यताम् इति करणस्य ज्ञापयितुम् संज्ञाशब्देन तुल्यताम् इति करणस्य इति ज्ञापयितुम् अत्र उभयो ग्रहणं वर्तते न हि अयं लोके तथा प्रसिद्धः लोके तथा एव रूपेण प्रसिद्धः नास्ति संज्ञार्थत्वे तु सम्प्रति ज्ञापिते यत्तत्र तत्रोच्यते इति करणः तत्तच्चेद् विवक्षा इति तदुत्पन्न भवति अर्थात् तादृशी यदा विवक्षा भवति तदैव तेन शब्देन तस्य अर्थस्य बोधः भवति अन्यथा न भवति इत्यर्थः अथ पौर्णमासी इति कोऽयं शब्दः अत्र पौर्णमासी इति शब्दः कथं निष्पद्यते अत्र पूर्णमास इति शब्दात् अत्र अण् प्रत्ययः तेन अत्र अणप्रत्यय कृते सति स्त्रीत्ववक्षायां पौर्णमासी इति भवति अथवा अत्र भिन्नः विग्रह एतस्य पूर्णो माह इति पूर्णमाह पूर्णमासः पूर्णो माह इति पूर्णमाह पूर्णमासः इति पूर्णमासः इयं पौर्णमासी एव रूपेण मा इति चन्द्रमः पूर्णः चन्द्रमा मा इति चन्द्रमा पूर्णः मा यस्मिन् इति पूर्णः मा इति पूर्णमाह पूर्णमाह अस्ति अस्मिन् अस्याम् सा पौर्णमासी इति मा इति चन्द्रमा उच्यते एवं रूपेण तस्य व्याख्यानं काशिकाग्रन्थे विहितमस्ति अधुना अत्र भाष्ये दृष्ट्या अत्र विचारः भवति सास्मिन् पौर्णमासी इति संज्ञाग्रहणम् सास्मिन् पौर्णमासी इत्यत्र संज्ञाग्रहणं कर्तव्यम् अत्र संज्ञा एव ग्रहणं क्रियते असंज्ञायां गरीयान् उपसंयोगः असंज्ञा अतः अक्रियमाणे हि संज्ञाग्रहणे गरीयान् उपसंयोगः कर्तव्यः अर्थात् तत्र मासार्धमासयोः इत्यवक्तव्यं स्यात् इह न भवेत् इह मा भूत् पौषी पौर्णमासी अस्मिन् पञ्चदशरात्रे दशरात्रे इति एतस्य स्वरूपं न स्यात् तदर्थमत्र असंज्ञायाम् इति गरीयान् उपसंयोगः असंज्ञा अक्रियमाणे संज्ञाग्रहकरणीय उपयोगः कर्तव्यः स्यात् अर्थात् मासार्धमाशयोः इत्यस्यापि कृते तत्र तथा ग्रहणं करणीयं स्यात् यदा संज्ञाम् इत्युच्यते तदा मासार्धमाससंवत्सराणां समेषां तत्र संज्ञा तथा भवति इति कृत्वा तत्तयैव तत्र संज्ञा एव तेषां समेषां ग्रहणं भवितुमर्हति संवत्सर पर्वणीति च वक्तव्यं स्यात् संवत्सर पर्वणीति च वक्तव्यं स्यात् भृतकमासे माधु तद् संवत्सर पर्वविषये तस्य ग्रहणं भवति पर्व इत्यनेन अत्र पर्वविशिष्टे अत्र ग्रहणे अत्र अमावस्यायाः पौर्णमास्याः ग्रहणं भवति अत एव संवत्सरग्रहणं पर्वग्रहणं संवत्सर पर्वणीति इति वक्तव्यम् इति कथ्यते तेन भृतकमासे न भवति भृतकमासार्थं मास परन्तु यः भृतकं कृतवान् तस्य ग्रहणं अत्र संवत्सरपर्वणीति इति प्रतीकमादाय कैयटः कर्तयति संवत्सरस्य द्वादशवर्षाणि मासान्ताः तत्र पर्वविशिष्टे मासे यथा स्यात् संवत्सरशब्दस्य प्रयोगः द्वादशपर्वणि संवत्सरस्य द्वादशपर्वाणि मासान्ताः द्वादशपर्वाणि मासान्ताः तत्र पर्वविशिष्टे मासे यथा स्यात्
भृतकमासा पौष्या पौर्णमास्या अतद्वती मास दिव्य देश भाजी पौष शब्द तत्र प्रयोग न सदर्थम अत्र क्रियते तेषां मास विपदेश यावत् कार्यं कृतवान् मास पर्यन्तं तावान् कालः मास शब्देन भृतक मास कथ्यते तद विषय पौष इत्यस्य शब्द प्रयोग न सदर्थम अत्र तथा विचार कृतः वर्तते अत्र उच्यते तत्र वक्तव्यम् अर्थात् तादृशः तेषां ग्रहणं न स्यात् एतेषामेव ग्रहणं स्यात् एतदर्थं किमपि वक्तव्यं वा उच्यते न वक्तव्यम् इति करणः क्रियते ततश्चेद् विवक्षा भविष्यति अतः एतेषामेव ग्रहणं येषां तत्र संज्ञारूपेण ग्रहणं वर्तते तत्रैव पौषः इत्यादि शब्दस्य प्रयोगः स्यात् अन्यस्य न स्यात् एतदर्थम् अत्र सास्मिन् पौर्णमासीति इत्यत्र संज्ञायाम् अतः संज्ञामित्यस्य ग्रहणं वर्तते इति पदस्यापि ग्रहणं वर्तते एवं रूपेण एतद् व्याख्यानम् अत्र भाष्यग्रन्थे एतस्य सूत्रस्य सञ्जातम् अधुना तत्र लघुसूत्रं वर्तते स्वरूपं लघु वर्तते व्याख्यानं तस्य लघु नास्ति इति विचारणीयमस्ति तत्सूत्रं वर्तते कस्येत् का शब्दः देवतायां प्रजापतेः वाचकः क इति प्रजापतिः अत्र वेदे एतस्य प्रयोगः वर्तते तत्र कस्माज्जायते तत्र प्रजापतेः जायते इति तत्र तस्य अर्थः तत्र शब्दः देवतायां प्रजापतेः वाचकः ततः पूर्वेण अणप्रत्ययः भवति अणप्रत्ययः सिद्धः इकारादेशार्थम् अत्र वचनम् तत्र इकारादेशार्थम् अत्र वचनं वर्तते कस्य इति अर्थात् कस्य इकारादेशः भवति प्रत्ययसन्नियोगेन यथा अत्र प्रयोगः भवति अत्र कायं हविः कायम् एक कपालं निर्वपेत् एव रूपेण उदाहरणं वर्तते अत्र क इति शब्दः इति विषये तत्र विचारितः यथा पूर्वे उक्तं कस्मै देवा हविषा विधेम कस्मै अनुब्रूहि इति तत्र वेदे प्रयोगः तादृशः वर्तते अत्र एवमेव अत्र विषये को देवता अस्य क इति देवता अस्य अत्र सास्य देवता इति सूत्रेण अत्र अर्थस्य स्थितिः भवति सास्य देवता इति सूत्रेण अणित्यस्य अधिकारः वर्तते तेन कः देवता अस्य इति विग्रहे क इति शब्दात् अत्र अणप्रत्ययः भवति अथ च अत्र ककारस्य इति अन्तादेशो भवति अत्र इकारादेशः भवति इकारादेशे सति अत्र कि अ इति जायते कि अ इत्यवस्थायां पूर्व तत्र अत्र इयः भवति तस्य वृद्धिर्जायते अचोणिति सूत्रेण वृद्धिर्भवति तेन ई इत्यस्य ऐ इति वृद्धिर्भवति अचोणिक सूत्रेण तेन कै अ इति भवति अत्र आयदेशे काय हवि इति शब्दः नपुंसकलिङ्गः अतः कायं हविः कायम् एककपालम् एवं रूपेण अत्र प्रयोगाः भवन्ति तु कायं हविः अर्थात् तत्र हिरण्यगर्भ प्रजापतिविषयकं हविः इति तस्य तात्पर्यं जायते एवं या प्रजापतिदेवताकं हविः इत्यपि तस्य अर्थः भवितुम् अर्हति इति काशिकाग्रन्थे विचारः सञ्जातः अधुना भाष्ये कीदृशः विचारः यस्येति लोपः कस्मान्न भवति अत्र अयं प्रश्नः शोभनः प्रश्नः भवता भाष्यकारेण उत्थापितः अत्र ककारस्य
स्थान यदा की इति भवति तेन की अ इति भवति। अत्र भव संज्ञायां जातायां यस्येति चेत् सूत्रेण इकारस्य लोपः स्यात्, तर्हि यस्येति लोपः कस्मान् न भवति। तदा उच्यते कस्य इत इति सूत्रेण यत् इत इत्यस्य विधानं वर्तते तस्य यस्येति च इति सूत्रेण लोपः स्यात्, तर्हि कस्येति सूत्रेण इकार विधानमेव व्यर्थं स्यात्। अतः अत्र इकार विधान इकारोच्चारण सामर्थ्यात् इति लिखितं वर्तते, किंतु इकारोच्चारण सामर्थ्यात् इत्यस्य मुख्यं तात्पर्यं किं भवति, इकार विधान सामर्थ्य इकार विधान सामर्थ्यात् तस्य लोपः न भवति। अथ यत् कायम हविः कथम तस्य संप्रेषः कर्तव्यः इति प्रश्नः भवति। यत् कायम हविः कथम तस्य संप्रेषः कथं करणीयः स्यात्। अत्र एतस्य विषये अत्र प्रश्नः संजातः, एतद् विषये अत्र भाष्यकारः कथयति यदि तावत् किमः कादेशः, अर्थात् किमः कादेशः भवति तदा कस्मै अनुब्रूहि इति भवितव्यम्, अथ न किमः अत्र का इति आदेशः भवति, तर्हि काय अनुब्रूहि इति भवितव्यम्। यद्यपि किमः अथापि न किमः उभयतः कस्मै अनुब्रूहि इति भवितव्यम्। सर्वस्य हि सर्वनाम संज्ञा क्रियते सर्वस्य प्रजापति प्रजापतिश्च का अर्थात् क्षम्यताम्, अत्र विषये एवमस्ति, अत्र यः कश्चन अपि किम् इति शब्दः वर्तते, यः सर्वस्य वाचकः वर्तते सर्वादिगण पठितस्य तस्य तादृशी अनुपूर्वी अस्त्येव। अतः गणपतितत्वं नाम गणपठितान् पूर्वीमत्वं, तादृश गणपठितान् पूर्वीमत्ता तत्र किम् इति शब्दे वर्तते एव, सर्वार्थवाचकत्वम् अपि अस्ति इति कृत्वा तस्य कृते तादृशः प्रयोगः तथा भवितुम् अर्हति। अतैव अत्र भाष्यकार यद्यपि किमः अथापि न किमः उभयथा कस्मै अनुब्रूहि इति भवितुम् अर्हति, कथं सर्वस्य हि सर्वनाम संज्ञा क्रियते सर्वस्य प्रजापति, सर्वस्य प्रजापति वाचकः भवति, प्रजापतिश्च कः भवति, एतद् विषये इत्थम् अत्र विचारं कृतवान् भाष्यकारः। अग्रे तावत् अपर आहिति विषये कथयति यद्येव किमः अथापि न किमः, यदि किं शब्दः वर्तते अथवा किं शब्दः नास्ति उभयथापि काय अनुगृहीत्यपि भवितव्यम्, कथं संज्ञोपसर्जनयो हि सर्वनाम संज्ञा प्रतिषिध्यते, संज्ञोपसर्जनीभूता न सर्वादय, अत्र क इति संज्ञा वर्तते प्रजापते, अरे अत्र कस्मै इति प्रयोगः कथं स्यात्, तेन काय अनुब्रूहीति स्यात् कस्मै अनुब्रूहीति न भवितव्यम् इति भाष्यकारस्य चिन्ता। तो संज्ञोपसर्जनयोः हि सर्वनाम संज्ञा प्रतिषिध्यते संज्ञा चैषा भवति। अतः अत्र कथं भवति कस्मै अनुब्रूहि, अग्रे तावत् एवमेव तत्र शब्दः समागतः कस्मै देव हविषा विधेम, अत्र कस्य इति प्रयोगः कथं भवति। सामान्यरूपेण अत्र क शब्दस्य यत्र पाठः तत्र भवति, किन्तु का इति संज्ञा यदा भवति तदा का तत्र कथं स्यात्, तत्र कस्मै इति स्वरूपं कथं स्यात्, तत्र काय अनुब्रूहित्येव स्यात् इति विषये अत्र विचारः कः करणीयः। यद्यपि भाष्यकारः तु अपर आहित्युक्ते तत्र समाधानद्वयम् अत्र भगवता भाष्यकारेण कृतम्। प्रथमं समाधानं वर्तते उभयथा तत्र सर्वनाम संज्ञा भवति सर्वस्य प्रजापति प्रजापतिश्च कः, अर्थात् सर्वे शब्दाः प्रजापतिवाचकाः भवन्तुम् अर्हन्ति इति कृत्वा तथा कर्तुं शक्यते। किन्तु अपर आह इत्यनेन किं शब्दः अत्र क शब्दः अत्र संज्ञावाची भवति, फलतः अत्र संज्ञा सर्वयोः न सर्वादयः इति
नियमस्य सत्वात् अत्र किम शब्दस्य अत्र सर्वनाम संज्ञा न स्यात् फलतः अत्र कस्मै इति स्यात् किमा कायतिका देशे कायो अनुब्रूहि इति रूपेण स्यात् इत्थमत्र व्याख्यानद्वयम् अत्र कृतवान् एतस्मिन् विषये यथा तत्र अपरो इति शब्दः मतं वर्तते तद्रीत्या तु अत्र एतस्य सर्वनाम संज्ञा अपि तत्र छांदसत्वात् भवतुमर्हति तेन कस्य भवतुमर्हति किन्तु लोके तु काय अनुब्रूहिते भवति एवं रीत्या अत्र एतस्य समाधानं विचारणीयं वर्तते एतद्विषये अत्र कैयटः अपि यद्यपि तत्र विचारयति कथयति यदा का शब्दस्य इकारादेशः तदा अयं परिहारः यदा तु तत्र इकारोच्चारणसामर्थ्यात् प्रतीकमतः यदा तु किमः मकारस्य इकारस्य यदा तु किमः मकारस्य तत्र इकारः तदा लोपेऽपि कायम् इति सिद्ध्यति यद्यपि का शब्दस्य इत्वेकते परत्वात् वृद्ध्या लोपो बाध्यते यथा श्रीर्देवता अस्य इति श्रायमिति भवति तथा परिहान्तरसद्भावात् एतद् भाष्यतानोक्तम् अथेति अत्र कल्पकार विप्रतिपत्त्या संशयः अध्वर्विणा होते सम्प्रेषः क्रियते यदि तावति प्रतीकम् आदाय कथयति किमः विभक्तौ कादेशं कृत्वा कस्य इति भवति यदि निरेशः कृता इत्यर्थः किं शब्दस्य प्रश्नाक्षेपयोरिति प्रजापतौ च वर्तते यथा प्रश्नाक्षेपोर्भवति तथा प्रजापतौ वर्तते अथ न किमः काय अनुब्रूहिति वक्तव्यम् इति विषये वदति यदा कशब्दस्यै कस्य इति निर्देशः इत्यर्थः सर्वस्य सर्वार्थवाचिनः इत्यर्थः सर्वश्च कार्यकारणयोरभेदात् इति तात्पर्यम् अत्र भाष्यग्रन्थ सर्वस्य सर्वनाम संज्ञा क्रियते इति भाष्यग्रन्थस्य तात्पर्यम् अत्र सर्वथा सर्वनाम सर्वार्थवाचिनः क शब्द सर्वनाम संज्ञा क्रियते प्रजापतिश्च कः सर्वादिषु क शब्दस्य अपाठेपि अन्वर्थ संज्ञा विधानः सर्वनाम संज्ञा भवति गणपाठः यः वर्तते सः प्रपञ्चार्थः वर्तते अतः अन्वर्थ संज्ञा विधानः सर्वनाम संज्ञा भवति येषां तु सकलं कृत्स्नम् इत्यादीनां सर्वनाम संज्ञा नेष्यते तेषां न बहुरित्यत्र न योग विभागात् तदभावा याग संप्रदानं देवता मंत्रस्तुत्यार्थः च अग्रे तावत् संज्ञा चैष इति यद्येवं कादेशात् कायो इति किमः न सिद्ध्यति एवं तर्हि कस्य इत्यत एव निपात्तात् कादेशः भविष्यति इति अदोषः एवं रूपेण अत्र विभिन्नाः समाधानविशेषाः यद्यपि दत्ताः सन्ति किन्तु तद्दृष्ट्या भाष्यग्रन्थः यः वर्तते स एव उचितः प्रतिभाति तयैव रीत्या अत्र समाधानं करणीयम् अथ च छान्दस विषये छान्दसत्वादेव समाधानम् अत्र स्वीकरणे इत्येव उक्त्वा अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतम्।